नमो भगवते वासुदेवाय। मैत्रेय उवाच निर्वेदवादिनीमेवं मनोर्दुहितरं मुनिः दयालुशालिनीमाह शुक्लाभिव्याहृतं स्मरन्। ऋषिरुवाच माखिदो राजपुत्रीत्थमात्मानं प्रत्यनिन्दिते भगवांस्तेऽक्षरो गर्भमदूरात् सम्प्रपत्स्यते। धृतौ व्रतासि भद्रन्ते दमेन नियमेन च तपोद्रविणदानैश्च श्रद्धया चेश्वरं भज। सत्त्वयाराधितः शुक्लो वितन्मन्मामकं यशः छेत्ता ते हृदयग्रन्थिमौदर्यो ब्रह्मभावनः। मैत्रेय उवाच देवहूत्यपि सन्देशं गौरवेण प्रजापतेः सम्यक् श्रद्धाय पुरुषं कूटस्थमभजद्गुरुम्। तस्यां बहुतिथे काले भगवान् मधुसूदनः कार्दमं वीर्यमापन्नो जज्ञेऽग्निरिव दारुणि। अवादयंस्तदा व्योम्निवादित्राणि घनाघनाः गायन्ति तं स्म गन्धर्वा नृत्यन्त्यप्सरसो मुदा। पेतुः सुमनसो दिव्याः खेचरैरपवर्जिताः प्रसेदुश्च दिशः सर्वा अम्भांसि च मनांसि च। तत्कर्दमाश्रमपदं सरस्वत्या परिश्रितं स्वयंभोः साकमृषिभिर्मरीच्यादिभिरभ्ययात्। भगवन्तं परं ब्रह्म सत्त्वेनांशेन शत्रुहन् तत्त्वसङ्ख्यानविज्ञप्त्यै जातं विद्वानजस्वराट्। सभाजयन् विशुद्धेन चेतसा तच्चिकीर्षितं प्रहृष्यमाणैरसुभिः कर्दमं चेदमभ्यधात्। ब्रह्मोवाच त्वया मे पचितिस्तात कल्पिता निर्व्यलीकतः यन्मे सञ्जगृहे वाक्यं भवान् मानदमानयन्। एतावत्येव शुश्रूषा कार्या पितरिपुत्रकैः बाढमित्यनुमन्येत गौरवेण गुरोर्वचः। इमा दुहितरः सभ्य तव वत्स सुमध्यमाः सर्गमेतं प्रभावैः स्वैर्ब्रह्मयिष्यन्त्यनेकधा। अतस्त्वमृषिमुख्येभ्यो यथाशीलं यथा रुचि आत्मजाः परिदेह्यद्य विस्तृणीहि यशो भुवि। वेदाहमाद्यं पुरुषमवतीर्णं स्वमायया भूतानां शेवधिं देहं बिभ्राणं कपिलं मुने। ज्ञानविज्ञानयोगेन कर्मणामुद्धरन् जटाः हिरण्यकेशः पद्माक्षः पद्ममुद्रापदाम्बुजः। एष मानविते गर्भं प्रविष्टः कैटभार्दनः अविद्यासंशयग्रन्थिं छित्त्वा गां विचरिष्यति। अयं सिद्धगणाधीशः साङ्ख्याचार्यैः सुसम्मतः लोके कपिल इत्याख्यां गन्ताते कीर्तिवर्धनः। मैत्रेय उवाच तावाश्वास्य जगत्स्रष्टा कुमारैः सह नारदः हंसो हंसेन यानेन त्रिधाम परमं ययौ। गते शतधृतौ क्षत्तः कर्दमस्तेन चोदितः यथोदितं स्वदुहित्रेः प्रादाद्विश्वसृजान्ततः। मरीचये कलां प्रादादनसूयामथात्रये श्रद्धामङ्गिरसे यच्छत्पुलस्त्याय हविर्भुवम्। पुलहा जगतिं युक्तां कृतवे च क्रियां सतीं ख्यातिं च भृगवे यच्छद्वसिष्ठायाप्यरुन्धतीम्। अथर्वणे ददाच्छान्तिं यया यज्ञो वितन्यते विप्रऋषभान् कृतोद्वाहान् सदारान् समलालयत्। ततस्तर्षयः क्षत्तः कृतदारा निमन्त्र्यतम् प्रातिष्ठन्नन्दिमापन्नाः स्वं स्वमाश्रममण्डलम्। स चावतीर्णन् त्रियुगमाज्ञाय विबुधऋषभम् विविक्त उपसङ्गम्य प्रणम्य समभाषत। अहो पापच्यमानानां निरये स्वैरमङ्गलैः कालेन भूयसा नूनं प्रसीदन्तीह देवताः।
बहुजन्मविपक्वेन सम्यग्योगसमाधिना द्रष्टुं यतन्ते जतयः शून्यागारेषु यत्पदम् स एव भगवानद्य हेलनन्दगणय्यनः गृहेषु जातो ग्राम्याणां यस्वानां पक्षपोषणः स्वीयं वाक्यमृतं कर्तुमवतीर्णोऽसि मे गृहे चिकीर्षुर्भगवान् ज्ञानं भक्तानां मानवर्धनः तान्येव तेभिरूपाणि रूपाणि भगवंस्तव यानि यानि च रोचन्ते स्वजनानामरूपिणः त्वां सूरिभिस्तत्त्वबुभुत्सयाद्धा सदाभिवादार्हणपादपीठम् ऐश्वर्यवैराग्ययशोबबोधवीर्यश्रियापूर्तमहं प्रपद्ये परं प्रधानं पुरुषं महान्तं कालं कविं त्रिवृतं लोकपालम् आत्मानुभूत्यानुगतप्रपञ्चं स्वच्छन्दशक्तिं कपिलं प्रपद्ये आस्माभिपृच्छेद्य पतिं प्रजानान् त्वयावतीर्णार्नवुताप्तकामः परिव्रजत्पदवीमास्थितो हञ्चरिष्ये त्वां हृदि युञ्जन् विशोकः श्रीभगवानुवाच मया प्रोक्तं हि लोकस्य प्रमाणं सत्यलौकिके अथा जनिमया तुभ्यं यदवोचमृतं मुने एतन्मे जन्मलोकेऽस्मिन् मुमुक्षूणां दुराशयात् प्रसङ्ख्यानाय तत्त्वानां सम्मतायात्मदर्शने एष आत्मबधो व्यक्तो नष्टकालेन भूयसा तं प्रवर्तयितुं देहमिमं विद्धि मया भृतम् गच्छ कामं मया पृष्टो मयि सन्न्यस्तकर्मणा जित्वा सुदुर्जयं मृत्युममृतत्वाय मां भज मामात्मानं स्वयं ज्योतिः सर्वभूतगुहाशयम् आत्मन्येवात्मना वीक्ष्य विशोको भयमृच्छसि मात्र आध्यात्मिकीं विद्यां शमनीं सर्वकर्मणां वितरिष्ये यया चासौ भयं चातितरिष्यति मैत्रेय उवाच एवं समुदितस्तेन कपिलेन प्रजापतिः दक्षिणीकृत्य तं प्रीतो वनमेव जगामः व्रतं स आस्थितो मौनमात्मैकशरणो मुनिः निस्सङ्गो व्यचरत्क्षोणीमनग्निरनिकेतनः मनो ब्रह्मणि युञ्जानो यत्तत्सदसतः परं गुणावभासे विगुण एकभक्त्यानुभाविते निरहङ्कृतिर्निर्ममश्च निर्द्वन्द्वः समदृक्स्वदृक् प्रत्यक्प्रशान्तधीर्धीरप्रशान्तोर्मिरिवोदधिः वासुदेवे भगवति सर्वज्ञे प्रत्यगात्मनि परेण भक्तिभावेन लब्धात्मा मुक्तबन्धनः आत्मानं सर्वभूतेषु भगवन्तमवस्थितम् अपश्यत् सर्वभूतानि भगवत्यपि चात्मनि इच्छाद्वेषविहीनेन सर्वत्र समचेतसा भगवद्भक्तियुक्तेन प्राप्ता भागवती गतिः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे कापिलेये चतुर्विंशोऽध्यायः सर्वत्र गोविन्दनामसङ्कीर्तनम् गोविन्द गोविन्द।